बालानां दण्डनम्। श्रीरङ्गपुरनामके ग्रामे श्रीनाथः नाम कश्चन पण्डितः गुरुकुलं चालयन् आसीत्। तस्य शिष्येषु गदाधरः विद्याधरश्च प्रमुखौ। तयोः विषये विशेषप्रीतिः आसीत् श्रीनाथस्य। विद्याभ्याससमाप्तेः अनन्तरं गदाधरः विद्याधरः च स्वग्रामं गतवन्तौ। गदाधरः स्वग्रामे एकां पाठशालाम् आरब्धवान्। अध्यापने तस्य विशेषरुचिः आसीत् एव। अतः अल्पे एव काले उत्तमः गुरुः इति कीर्तिं प्राप्तवान् सः। तस्य कीर्तिं ज्ञात्वा कन्यापिता कश्चन स्वपुत्रीं दमयन्तीं तस्मै दत्तवान्। केचन मासाः अतीताः। दमयन्ती सुन्दरं पुत्रं प्रसूतवती। तस्य पुत्रस्य नाम सुन्दरः इति कृतम्। सुन्दरः 2 वर्षीयः जातः। अथ कदाचित् विद्याधरः स्वपत्न्या अनसूयया 2 वर्षीयेण पुत्रेण चन्द्रनाथेन च सह आत्मीयस्य मित्रस्य गदाधरस्य गृहम् आगतवान्। दीर्घकालानन्तरं परस्परं मिलितौ गदाधरः विद्याधरश्च नितरां सन्तुष्टौ जातौ। कुशलप्रश्नानन्तरं विद्याधरः स्वविषये उक्तवान्। अहं नगरे वाणिज्येन प्रभूतं धनं सम्पादयन् सुखेन अस्मि इति। गदाधरः अपि स्ववृत्तिविषये कुटुम्बसुखदुःखादिविषये च सर्वम् उक्तवान्। यदा एतौ एवं वार्तालापं कृतवन्तौ आस्तां तदा तयोः पत्न्यौ अपि जल्पने मग्ने आस्ताम्। केनापि बालौ न लक्षितौ एव। अत्रान्तरे चन्द्रनाथः उच्चैः रोदनं कृतवान्, यतः सुन्दरः तं ताडितवान् आसीत्। एतद् दृष्ट्वा धावन् गतः विद्याधरः पुत्रम् उन्नीय सान्त्वयन् गदाधरम् उक्तवान्, मित्र, भवतः पुत्रः दुश्चेष्टापरः। अल्पवयस्के बाले एषा प्रवृत्तिः नितराम् अशोभावः इति। तदा गदाधरः हसन् उक्तवान्, मम पुत्रस्य बुद्धिमत्ता अपूर्वा। यद्यत् वदामः तत् सर्वं श्रद्धया शृणोति सः, किन्तु तस्य प्रमुखः दोषः नाम अन्यबालानां ताडनम्। तस्य एतं दुर्गुणं वयं निवारयितुं न शक्तवन्तः एव। अतः लघुबालान् तस्य समीपं वयं न प्रेषयामः एव। अद्य वार्तालापसमये मया मपत्न्या च एतत् विस्मृतम् आसीत्, अतः एवं प्रवृत्तम् इति। किं हासेन पुत्रः दुश्चेष्टां यथा न कुर्यात् तथा उपायं चिन्तयतु प्रथमम् इति कोपेन उक्तवान् विद्याधरः। 2 वर्षीयः अल्पबालः सः अस्माभिः बोधितः चेदपि किं वा अवगच्छेत् इति पृष्टवान् गदाधरः। तदा विद्याधरः उक्तवान्, मम पुत्रस्य अपि एतादृशः दुरभ्यासः आसीत्। समये मया सः सम्यक् ताडितः। तेन तस्य एषा प्रवृत्तिः अपगता। इदानीं कमपि न ताडयति सः इति। यावत् विवेकः उदितः न भवति तावत् ताडनादिदण्डनेन अपि न किमपि प्रयोजनम्। प्रतिदिनम् अपि तम् अहं बोधयन् भवामि, एवं न करणीयम् इति। 2 वर्षाणाम् अनन्तरं सः एतत् अवगच्छेत् इति भाति मम इति उक्तवान् गदाधरः। भवतः पुत्रस्य व्यवहारस्य दर्शनात् भासते यत् तस्य बोधनार्थं केनापि प्रयत्नः क्रियमाणः एव नास्ति इति उक्तवान् विद्याधरः। अनन्तरदिने विद्याधरः पत्नीपुत्राभ्यां सह स्वगृहं गतवान्। विद्याधरे महती श्रद्धा आसीत् गदाधरस्य। अतः
सः विद्याधरस्य वचनस्य अनुगुणं पुत्रस्य दण्डनम् आरब्धवान्। सुन्दरः अल्पां दुश्चेष्टां करोति चेदपि गदाधरः तं ताडयति स्म। एतेन सुन्दरस्य दुश्चेष्टाः नान्यूनी जाताः। किन्तु सुन्दरः पितुः भीतः जातः। पितुः छायादर्शनमात्राम् एव सः महतीं भीतिं प्राप्नोति स्म। अतः कदापि सः पितुः समीपम् एव न आगच्छति स्म। अथ कदाचित् आचार्यः श्रीनाथः गदाधरस्य गृहम् आगतवान्। सः गदाधरम् उक्तवान्, शिष्य, पुत्रसमानः इति स्मृतयः वदन्ति। अतः भवतः पुत्रः मम पौत्रसमः। कुत्र सः भवतः पुत्रः? तम् आह्वयतु तावत् इति। तदा गदाधरः पत्नीम् आहूय गुरोः आशयं श्रावयित्वा ततः निर्गतवान्। असमये गदाधरस्य निर्गमनं दृष्ट्वा आश्चर्यम् अनुभवन् श्रीनाथः सुन्दरं प्रीत्या आहूतवान्। वत्स, आगच्छतु अत्र इति। सुन्दरं प्रीत्या लालयन्तं श्रीनाथम् उद्दिश्य दमयन्ती, आर्यपुत्रस्य दर्शनमात्रात् भीत्या कम्पते एषः, अतः आर्यपुत्रः इतः निर्गतः इति वदन्ती प्रवृत्तं सर्वं निवेदितवती। तदा श्रीनाथः गदाधरम् आहूय, किं विवेकः सर्वथा नष्टः भवतः? अन्यस्य वचने विश्वासः अल्पे बाले राक्षसी व्यवहारः किं शोभते? इति वदन् सम्यक् तर्जितवान्। गुरुवर्य, विद्याधरः मम आत्मीयः आदर्शप्रतीकं च। गम्भीरचिन्तनस्य फलं भवति तस्य वचनम्। अतः तस्मिन् विश्वासः कुतः मया? इति उक्तवान् गदाधरः। एतत् श्रुत्वा श्रीनाथः उक्तवान्, विद्याधरस्य चिन्तनं कीदृशम् इत्यादिकम् अहं जानामि। बालानां व्यवहारः कीदृशः भवति इति न जानाति भवान्। बाल्ये योग्यस्य पोषणस्य अभावात् एव अपराधप्रवृत्तिमन्तः निर्मिताः भवन्ति। प्रीतिपूर्णव्यवहारात् बोधनात् च बालाः परिष्कृताः भवन्ति, न तु दण्डनेन। दण्डनात् बालानां परिष्कारः शक्यः इति तु अस्माकं भ्रान्तिः एव। प्रीतिः एव फलदायिनी, न तु दण्डनम्। अतः पुत्रेण सह प्रीत्या व्यवहरतु सदापि इति। एतावता अपि गदाधरस्य मनः न समाहितम्। एतत् अवगच्छन् श्रीनाथः पुनः उक्तवान्, आगच्छतु भवान् मया सह, विद्याधरं दृष्ट्वा आगच्छाम। तेन भवतः सन्देहः निवृत्तः भवेत् इति। अनन्तरदिने प्रस्थाय तौ विद्याधरस्य गृहं प्राप्तवन्तौ। विद्याधरः मित्रं गुरुं च आदरेण स्वीकृतवान्। वार्तालापसमये श्रीनाथः गदाधरस्य पुत्रस्य दुश्चेष्टाः उपवर्णितवान्। तत् श्रुत्वा विद्याधरः असन्तोषेण, दुश्चेष्टापराः बालाः मह्यं न रोचन्ते, अतः एव सुन्दरः दण्डनेन निग्रहणीयः इति मया सूचितम् इति उक्तवान्। विद्याधर, दुश्चेष्टापरत्वं बालानां स्वभावः। केनचित् प्रमाणेन तत् अस्माभिः सोढव्यम्। तेषां सद्व्यवहारं दृष्ट्वा सन्तोष्टव्यम् अस्माभिः। दण्डनात् एतादृशबालानां स्वभावस्य परिष्कारः न भवति इति उक्तवान् श्रीनाथः। किन्तु एतम् अंशं न अङ्गीकृतवान् विद्याधरः। रात्रौ भोजनसमये अनसूया त्रयाणां कृते अपि कटं प्रसार्य भोजनपात्रं प्रसारितवती। सर्वे सम्भाषणं कुर्वन्तः भोजनम् उद्युक्ताः अभवन्। तत्समये बालः चन्द्रनाथः जलकलशं गृहीत्वा इतस्ततः अटनम् आरब्धवान्। तद्दृष्ट्वा आचार्यः श्रीनाथः
आतङ्कमिश्रितेन स्वरेण सः जलं पातयेत्। ततः कलशं स्वीकरोतु भवती इति अनसूयाम् उक्तवान्। अनसूया चन्द्रनाथः कलशं स्वीकर्तुम् उद्युक्ता। तदा विद्याधरः मास्तु कलशस्वीकरणम्। ततः कलशः स्वीकृतः चेत् उच्चैः रोदनं कुर्यात् सः। यदि तस्य रोदनस्य आरम्भः भवति तर्हि स्थगनं क्लेशाय। अन्यच्च सः कलशं दृढं गृहीतवान् अस्ति इत्यतः कलशपतनस्य भीतिः तु सर्वथा नास्ति इति। अत्रान्तरे चन्द्रनाथः पितुः भोजनपत्रे जलं पातितवान्। एतद्दृष्ट्वा यदा विद्याधरः आसनात् उत्थितः तदा श्रीनाथः उक्तवान्, वत्स, अल्पवयस्कस्य तस्य विवेकः अपि अल्पः एव, अतः इदानीं तं मा ताडयतु कृपया इति। तदा विद्याधरः आश्चर्येण, एतस्य अल्पस्य कारणनिमित्तम् अहं किमर्थं तं ताडयेयम्? भोजनपात्रे पतितं जलं बहिः क्षेप्तुम् अहम् उद्युक्तः इति उक्तवान्। एतत् श्रुत्वा श्रीनाथः गदाधरं पश्यन्, अल्पबालैः यदि दोषः क्रियते तर्हि ते दण्डनीयाः इत्येतस्मिन् विद्याधरवचने विश्वासः कृतः आसीत् खलु भवान्? किन्तु विद्याधरस्य व्यवहारः एतादृशप्रसङ्गे कथं भवति इति इदानीं प्रत्यक्षं द्रष्टं खलु इति उक्तवान्। सर्वं श्रुत्वा मूकत्वं गतः विद्याधरः श्रीनाथः गदाधरयोः आगमनोद्देशं जानन्, गुरुवर्य, मदीयः दोषः इदानीं मया अवगतः अस्ति, कृपया क्षन्तव्यः अहम् इति प्रार्थितवान्। शिष्यस्य वचनं श्रुत्वा श्रीनाथः, वत्स, किं खेदेन ये बालानां दण्डनम् उपदिशन्ति ते अपि स्वपुत्रविषये तावत् मृदुतया एव व्यवहरन्ति। बालानां विषये मृदुता एव शोभते। अतः भवता कृतं युक्तमेव। इतः परं कदापि कमपि बालदण्डनं मा उपदिशतु इति उक्तवान्। ततः आरभ्य गदाधरविद्याधरौ स्वपुत्रौ प्रीत्या एव पश्यन्तौ विवेकं बोधयितुं प्रयत्नं कुर्वन्तौ सुखेन जीवितवन्तौ। कथा समाप्ता।